प्रधानमंत्री नरेंद्र मोदी उत्तर प्रदेश मध्य प्रदेश तमिलनाडु राज्येषु भाजपा दलस्य प्रत्याशिनां कृते कुर्यात् जनसभाः। चेन्नई नगरे भवेत् मार्ग प्रदर्शन यात्रा। अमित शाहं समेत्य नैकाः मुख्य प्रचारकाः देशे करिष्यन्ति नैर्वाचनिक प्रचारम्। विपक्षदलानां नेतारः अपि नैर्वाचन संगरे सन्ति। कांग्रेस समाजवादी आरजेडी इत्येतानि दलानि समेत्य संयुतेः सर्वाणि दलानि पूर्णशक्त्या कुर्वन्ति प्रयासम्। दक्षिणराज्येषु वामदलानि अपि कुर्वन्ति राजनैतिकप्रचारम्। सीएए इति नागरिकता संशोधन विधेः प्रवर्तनानन्तरं सर्वोच्च न्यायालये एतस्य स्थगनार्थं याचिकाः प्रस्तुताः। याचिकासु गतवादश्रवणे सर्वोच्च न्यायालयेन केंद्र प्रशासनात् प्रत्युत्तरं याचितमासीत्। दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः अवैध धनशोधन प्रकरणे प्रवर्तन निर्देशालयेन निगडितः आसीत्। निगडनं विरुध्य कृतायां याचिकायां दिल्लीस्थितः उच्च न्यायालयः अद्य श्रावयेत् निर्णयम्। के कविता इत्यस्याः अपि न्यायिकनिगडनस्य अन्तिमः दिवसः। चैत्र शुक्ल प्रतिपत्तिथिः अद्य सनातन नववर्षस्य आरम्भः अथ च नवरात्र पर्वणः प्रथमं दिनम्। अद्य जगदम्बायाः दुर्गायाः प्रथमस्वरूपस्य देव्याः शैलपुत्र्याः पूजार्चनं विधीयते। गुडी पड़वा उगादि इत्येते समेत्य अन्यपर्वणामपि उल्लासः। अमेरिका कनाडा मेक्सिको देशेषु दृष्टिंगतं पूर्ण सूर्यग्रहणस्य दुर्लभदृश्यम्। दिवसे एव रात्रिवत् अनुभवः। प्रायः 54 वर्षाणि अनन्तरं सुदीर्घतमं ग्रहणमेतत्। भारतीय टेनिस क्रीडकः सुमित नागलः इतिहासं रचितवान्। मोन्टे कार्लो मास्टर्स टेनिस प्रतियोगितायां प्रथमचक्रे विजेता असौ प्रथमः भारतीयः संवृत्तः। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। ऐषमः लोकसभा निर्वाचनाय प्रचारः सजवं प्रवर्तमानः अस्ति। सर्वदलानि स्वीय प्रत्याशिभ्यः प्रचाररतानि सन्ति। एतस्मिन् हि क्रमे प्रधानमन्त्री नरेंद्र मोदी अपि भाजपादल प्रत्याशिभ्यः प्रचाररतः अस्ति। असौ अद्य 3 राज्येषु प्रचारं कुर्यात्। उत्तरप्रदेशस्य पीलीभीत इत्यत्र, मध्यप्रदेशस्य बालाघाट इत्यत्र सः नैर्वाचनिक जनसभाः सम्बोधयेत्। अथ च तमिलनाडु राज्यस्य चेन्नई नगरे नैर्वाचनिक प्रचार यात्राम् असौ कुर्यात्। सीएए इति नागरिकता संशोधन विधेः प्रवर्तनानन्तरं सर्वोच्च न्यायालये एतस्य स्थगनार्थं याचिकाः प्रस्तुताः आसन्। तासु याचिकासु गतमासे वादश्रवणे सर्वोच्च न्यायालयेन स्पष्टीकृतमासीत् यत् अस्मिन् विधौ अधुना स्थगनं न भविष्यति। मुख्य न्यायाधीशस्य डी.वाई. चन्द्रचूडस्य अध्यक्षतायुतेन पीठेन उक्तमासीत् यत् उभयपक्षौ लिखित संक्षिप्तवृत्तं प्रस्तुयेताम्। तावत् केन्द्र प्रशासनम् अप्रैल मासस्य 8 दिनाङ्कं यावत् प्रत्युत्तरं दद्यात्। याचिकायां सीएए इत्येतद् विरुद्धं लिखितमासीत् यत् धर्माधारितम् अप्रवासिनः नागरिकतां प्रदानस्य विधिः धर्मनिरपेक्षतायाः मौलिकसिद्धान्तस्य उल्लङ्घनमस्ति। नागरिकता संशोधन विधिना प्रथमवारं देशे धर्माधारेण अफगानिस्तान, बांग्लादेश, पाकिस्तान देशेषु अवैध प्रवासिनः भारतीय नागरिकता प्रदानस्य प्रावधानमस्ति। धर्माधारेण नागरिकता प्रदानं संविधानस्य 14 अथ च 21 अनुच्छेदयोः उल्लङ्घनमस्ति। केन्द्र प्रशासनेन मार्च मासस्य 11 दिनाङ्कं यावत् नागरिकता संशोधन विधेः अधिसूचना ख्यापिता आसीत्। प्रधानमंत्री नरेंद्र मोदी छत्तीसगढ़ राज्यस्य बस्तर जनपदे विशाल जनसभां सम्बोधितवान्। देशे सर्वत्र पुनः मोदी प्रशासनम् इत्येतस्य स्वरस्य घोषं निर्दिश्य प्रधानमन्त्रिणा गत 10 वर्षेषु देशे जातानां विकासकार्याणां गणना कृता। जनजातीय कल्याणार्थं विहितानां कार्याणां विषये अपि तेन विशेषतः निगदितम्। महामारीकाले निःशुल्कं सूच्यौषधीकरणं, निःशुल्क भोजन प्रदानादिकं च प्रतिपाद्य असौ अवदत् यत् सः स्वयमेव निर्धनपरिवारस्य अस्ति, अतः सः निर्धनानाम् आवश्यकताः अवगच्छति। प्रधानमंत्री आयुष्मान भारत, जनौषधि योजना इत्यादीनां प्रशासनगतोपक्रमाणां विषये अपि अत्र प्रोक्तवान्।
प्रधानमन्त्रिणा कांग्रेस दलम् अथ तत्सम्पादितं दलसंयुतिविषयं च आलक्ष्य तेन प्रबलतया अत्र पुनरपि प्रहृतम्। मध्यप्रदेशस्य सिवनी जनपदस्य धनौरा लोकसभासनतः प्रत्याशीभूतः ओंकार सिंहः मरकाम इत्यस्य कृते कांग्रेस दलीयः नेता राहुल गान्धी जनसभां सम्बोधितवान्। एतस्य देशस्य अथ एतस्य च भूमेः प्रथमस्वामिनः आदिवासिनः एव इति सः अत्र प्रत्यपादयत्। राहुल गान्धी उक्तवान् यत् वनवासिनः आदिवासिनः च इत्येतौ द्वौ भिन्नौ शब्दौ स्तः। तेषां पृष्ठतः च द्वौ भिन्नौ विचारौ अपि स्तः इति ध्यातव्यम् अस्माभिः इति। वनवासी शब्द के पीछे एक विचारधारा है। सबसे पहले जो आपका इतिहास है, आपकी हिस्ट्री है, आपकी भाषाएं हैं, आपके जीने का तरीका है, उसको ये शब्द मिटाने की कोशिश करता है। वनवासी का मतलब आप जंगल में रहते हो, जंगल में आपको कैसे अधिकार मिलेगा। आदिवासी का मतलब आप ओरिजिनल मालिक हो, देश के पहले मालिक हो, और पहले मालिक का देश के धन पर, जल पर, जमीन पर, जंगल पर अधिकार बनता है। कांग्रेस दलीयं लोकसभा निर्वाचनपरं घोषणापत्रम् आक्षिपन् भाजपा इत्येतत् दलाध्यक्षः जेपी नड्डा इत्यसौ अवदत् यत् एतद् वस्तुतः मुस्लिम लीग इत्यस्य घोषणापत्रम् इव अस्ति। यथा मुस्लिम लीग इत्येतत् धर्मस्य आधारेण आरक्षणप्रदानं समर्थ्य देशस्य विभाजनाय आयासितमासीत् तथैव कांग्रेस दलमपि देशस्य विनाशार्थमेव वस्तुतः घोषणापत्रमेतत् कल्पितमस्ति इति सर्वतः प्रतिभाति। मैंने कांग्रेस के मैनिफेस्टो को देखा, मुझे आश्चर्य हुआ कि यह कांग्रेस पार्टी का मैनिफेस्टो है या मुस्लिम लीग का मैनिफेस्टो है। देश को बांटने के लिए और सत्ता को हथियाने के लिए कहां तक कांग्रेस पार्टी जा सकती है, इसका अंदाजा नहीं लगाया जा सकता। जिस मुस्लिम लीग ने 1929 में धर्म के आधार पर आरक्षण की बात कही थी, आज उसी बात को कांग्रेस पार्टी दोहरा रही है। यानी सत्ता की लोलुपता में, सत्ता के लालच में देश को कहां पहुंचाएगी कांग्रेस पार्टी, इसका अंदाजा लगाना भी मुश्किल है। कांग्रेस दलीया प्रवक्त्री सुप्रिया श्रीनेत इत्येषा तावदुक्तवती यत् कांग्रेस दलीयं घोषणापत्रं न्यायस्य पञ्चस्तम्भेषु वस्तुतः समाधृतमस्ति। असौ उक्तवती यत् कांग्रेस दलीयं लोकसभा निर्वाचनपरं घोषणापत्रम् एतत् देशस्य भविष्यम् आलक्ष्य योजनापत्रकस्वरूपमस्ति, यच्च कोटिशः जनानाम् आकांक्षाणां प्रतीकभूतमपि अस्ति। केंद्रीय मंत्री अनुराग सिंह ठाकुरः डीएमके इत्येतत् दलं वाचा प्रहृतवान् अस्ति। तेन उक्तं यत् कच्चतीवो इत्येतस्य द्वीपस्य विषये दलम् एतत् किमर्थं मौनम् आलम्बमानम् इति। श्रीलंका देशाय देशस्य भूभागप्रदानविषये डीएमके इत्येतत् दलं कथमपि आक्षेपं न प्रकटितवत्। एकतः डीएमके इत्येतत् दलं तमिलजनानां गौरवस्य विषये वदति, परम् अधुना देशस्य भागः श्रीलंका देशाय दातव्यः इति विषये सहमत्यनुगुणं मौनमस्ति वा इति। Why DMK is silent on the issue of Kachativu Island given by the Congress party? Why is he silent? Is he okay with giving away one part of the country to Sri Lanka? Why are they silent? Does he agree with the decision of the Congress party? Why are they mum? On one hand, they talk about the Tamilian glory. On the other hand, they are silent on the issue of Kachativu Island. कांग्रेस दलेन अधुनावधि अपि स्वप्रतिष्ठित लोकसभासनतः अमेठी इत्यतः न किमपि प्रत्याशित्वं समुद्घुष्टमस्ति।
एतस्मिन् विषये अमेठितः भाजपा इत्येतस्य दलस्य प्रत्याशिनी स्मृति ईरानी इत्यसौ उक्तवती यत् राहुल गान्धेः विषये कांग्रेस दलस्य अन्तः विवादः जायमानः अस्ति इति। तावत् वस्तुतः कांग्रेस दले तु एकः समूहः अस्ति यः इच्छति यत् एकस्याः महिलायाः कृते नेतृत्वं प्रदत्तं भवेदिति। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः अवैधधनशोधनप्रकरणे प्रवर्तननिदेशालयेन निगडितः आसीत्। एतद् निगडनं विरुध्य कृतायां याचिकायां दिल्लीस्थितः उच्चन्यायालयः अद्य निर्णयं श्रावयेत्। न्यायमूर्तिः स्वर्णकान्ता शर्मवर्या अपराह्ने प्रायः 2:30 एतस्मिन् प्रकरणे निर्णयं कुर्यात्। एप्रिल् मासस्य तृतीये दिने प्रवर्तननिदेशालयस्य अथ केजरीवालस्य अधिवक्तॄणां विषयश्रवणानन्तरं न्यायमूर्तिः स्वर्णकान्ता शर्मवर्यया एतस्मिन् वादप्रकरणे स्वनिर्णयः सुरक्षितः कृतः आसीत्। अद्य चैत्रशुक्लप्रतिपत्तिथिः अस्ति, अर्थात् सनातननववर्षस्य आरम्भः। अद्य एव नवरात्रपर्वणः प्रथमं दिनमस्ति। अद्य जगदम्बायाः दुर्गायाः प्रथमस्वरूपस्य देव्याः शैलपुत्र्याः पूजार्चनं विधीयते। अस्मिन् दिवसे कलशस्थापनात् परं मातुः पूजार्चनम् आरार्तिक्यं क्रियते। मान्यता अस्ति यत् माता शैलपुत्री हिमालयस्य पुत्री अस्ति। शास्त्रानुसारं मातुः शैलपुत्र्याः विधिविधानेन पूजनेन उपासनया च भक्ताः मानवृद्धिम् आप्नुवन्ति। उत्तमस्वास्थ्येन सहैव सुखसौभाग्यस्य प्राप्तिर्भवति। एतदवसरे प्रसिद्धेषु मन्दिरेषु देव्याः पराम्बायाः अर्चनं प्रवर्तमानमस्ति। IPL प्रतियोगितायाम् अद्य पंजाब किंग्स अथ च सनराइजर्स हैदराबाद दलयोः मध्ये स्पर्धा भविष्यति। अङ्कतालिकायां सनराइजर्स दलं 5मं स्थाने अथ च पंजाब किंग्स दलं च 6ठे स्थाने विराजते। भारतीय टेनिस क्रीडकस्य सुमित नागल इत्यस्य उत्कृष्टप्रदर्शनं प्रवर्तमानमस्ति। सुमित नागल इत्यसौ मोन्टे कार्लो मास्टर्स टेनिस इति प्रतियोगितायाः प्रथमचक्रीये क्रीडाद्वन्द्वे इटली देशस्य मैथ्यू अर्नाल्डी इत्येतत् 5-7, 6-2, 6-4 इत्यङ्कैः पराजितवान्। एतत् तावत् प्रथमवारमस्ति यदा कश्चन भारतीयः एतस्यां प्रतियोगितायां प्रथमचक्रीयं द्वन्द्वं विजितवान् इति। अधुना एतत् वार्तासंस्करणं सम्पद्यते। पुनः एकवारं भवद्भ्यः सर्वेभ्यः नवसंवत्सरस्य शुभकामनाः। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। लालन की जा